ओम श्री परमात्मने नमः। अथ द्वाविंशोऽध्यायः। राजोवाच यदेतद्भगवत् आदित्यस्य मेरुं ध्रुवं च प्रदक्षिणेन परिक्रामतो राशीनाम् अभिमुखं प्रचलितं च प्रदक्षिणं भगवतोपवर्णितम् अमुष्य वयं कथम् अनुमीमहीति सहोवाच। यथा कुलालचक्रेण भ्रमतः सह भ्रमतां तदाश्रयाणां पिपीलिकादीनां गतिरन्यैव प्रदेशान्तरेषु उपलभ्यमानत्वादेवं नक्षत्रराशिभिरुपलक्षितेन कालचक्रेण ध्रुवं मेरुं च प्रदक्षिणेन परिधावता सह परिधावमानानां तदाश्रयाणां सूर्यादीनां ग्रहाणां गतिरन्यैव नक्षत्रान्तरे राश्यन्तरे चोपलभ्यमानत्वात् स एष भगवन् आदिपुरुष एव साक्षात् नारायणो लोकानां स्वस्तय आत्मानं त्रयीमयं कर्मविशुद्धनिमित्तं कविभिरपि च वेदेन विजिज्ञास्यमानो द्वादशधा विभज्य षट्सु वसन्तात्ऋषु यथोपजोषमृतगुणान् विदधाति तमेतम् इह पुरुषाश्रया विद्यया वर्णाश्रमाचारानुपथा उच्चावचैः कर्मभिर्आम्नायतैर्योगवितानैश्च श्रद्धया यजन्तो वज्ञसा श्रेयः समधिगच्छन्ति। अथ स एष आत्मा लोकानां द्यावा पृथिव्योरन्तरेण नभोवलयस्य कालचक्रगतो द्वादशमासान् भुङ्क्ते राशिसंज्ञान् संवत्सरा अवयवान्मासा पक्षद्वयः दिवा नक्तं चेति सपादर्क्षद्वयम् उपदिशन्ति यावता षष्ठमंशं भुञ्जीत सा वै ऋति उपदिश्यते संवत्सरावयवः। अथ च यावत् अर्धेन नभो वीथ्या प्रचरति तं कालमयनमाचक्षते। अथ च यावन्नभोमण्डलं सह द्यावा पृथिव्योर्मण्डलाभ्यां कार्त्स्येन सह भुञ्जीतं तं कालं संवत्सरम् परिवत्सरमिडावत्सरम् अनुवत्सरं वत्सरमिति भानोर्मान्द्ये शीघ्रैः समगतिभिः समामनन्ति। एवं चन्द्रमा अर्कगविस्तिभ्य उपरिष्टालक्ष्ययोजनत उपलभ्यमानो अर्कस्य संवत्सरभुक्तिं पक्षाभ्यां मासभुक्तिं सपादर्क्षाभ्यां दिनेनैव पक्षभुक्तिमग्रचारी द्रुततरङ्गमनोभुङ्क्ते। अथ चापूर्यमाणाभिश्च कलाभिरमराणां क्षीयमाणाभिश्च कलाभिः पितॄणाम् अहोरात्राणि पूर्वपक्षापरपक्षाभ्यां वितन्मानः सर्वजीवनिवः प्राणौ जीवश्चैकमेकं नक्षत्रां त्रिंशतां मूर्तैर्भुङ्क्ते। स एष षोडशकला पुरुषो भगवान् मनोमयो अन्यमयो अमृतमयो देवपितृमनुष्यभूतपशुपक्षिसरीसृपविरुधां प्राणाप्यायनशीलत्वात् सर्वमय इति वर्णयन्ति। तत् उपरिष्टात् त्रिलक्षयोजनतो नक्षत्राणि मेरुं दक्षिणेनैव कालायन ईश्वरो योजितानि सहाभिजिता अष्टाविंशतिः। तत् उपरिष्टादुशना द्विलक्षयोजनतः उपलभ्यते पुरतः पश्चात् सहैव वार्कस्य शैघ्र्यमान्द्यसाम्याभिर्गतिभिरर्कवच्चरति लोकानां नित्यदानुकूल एव प्रायेण वर्षयंश्चारेणानुमीयते। सः वृष्टिविष्टभ्य ग्रहोपशमनः
उशनसा बुधो व्याख्यायत् तत् उपरिष्टाद् द्विलक्षयोजनतो बुधा सोमसुत उपलभ्यमाना प्रायेण शुभकृत्याद्यार्काद् व्यतिरिच्येत तदाति वाताभ्रप्रायाणा दृष्टादिभयमाशंसते अत ऊर्ध्वमङ्गारकोऽपि योजनलक्ष्यद्वितय उपलभ्यमानस्त्रिभिः पक्षैरेकैकशो राशीन्द्वादशानुमुङ्कते यदि न वक्रेणा विवर्तते प्रायेणा शुभग्रहो अगशंसः तत् उपरिष्टाद् द्विलक्षयोजनान्तर्गतो भगवान् बृहस्पतिरेकैकस्मिन् रासौ परिवत्सरं चरति यदि न वक्रा स्यात् प्रायेणानुकूलो ब्राह्मणकुलस्य तत् उपरिष्टाद्योजनलक्षद्वयात् प्रतीयमाना शनैश्चरा एकैकस्मिन् रासौ त्रिषन्मासान् विलम्बमानः सर्वाणीवानुपरेति तावद्भिरनुवत्सरैः प्रायेण हि सर्वेषां शान्तिकरा तथा उत्तरस्मादृशय एकादशलक्षयोजनान्तर् उपलभ्यन्ते य एव लोकानां समनुभावयन्तो भगवतो विष्णोर्यत् परमं पदं प्रदक्षिणं प्रक्रमन्ति। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचमे स्कन्धे ज्योतिषचक्रवर्ण्ये द्वाविंशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी महाराज की जय। अथ त्रयोविंशोऽध्यायः। श्रीशुकुवाच अथ तस्मात् परतस्त्रयोदशलक्षयोजनान्तरतो यद्विष्णो परमं पदम् अभिवदन्ति यत्र महाभागवतो ध्रुवोत्तानपादिरङ्गिनेन्द्रेण प्रजापतिना कश्यपेन धर्मेण च समकालयुग्भिः स बहुमानं दक्षिणता क्रियमाण इदानीमपि कल्पजीवीनामाजीव्य उपासते तस्येहानुभाव उपवर्णितः स हि सर्वेषां ज्योतिर्गणानां ग्रहनक्षत्रादीनाम् अनिमेषेणाव्यक्तअंशा भगवता कालेन भ्राम्यमाणानां स्थाणुरिवष्टभ्य ईश्वरेण वेता शश्वतो भासते यथा मेढस्तम्भ आक्रमणपशवः संयोजितास्त्रिभिः सवनैर्यथास्थानं मण्डलानि चरन्त्येवं भगणाग्रहादया एतस्मिन्नन्तर्वर्योगेन कालचक्र आयोजिता ध्रुवम् एवावलम्ब्य वायुनोदीर्यमाणा आकल्पान्तं परिचक्रमन्ति नभसि यथा मेघा सेनादयो वायुवशाः कर्मसारथयाः परिवर्तन्ते एवं ज्योतिर्गणाः प्रकृतिर्पुरुषसंयोगानुगृहीता कर्मनिर्मितगतयो भुवि न पतन्ति। केचनैतज्ज्योतिर्नीकं शिशुमारसंस्थानेन भगवतो वासुदेवस्य योगधारणायाम् अनुवर्णयन्ति। यस्य पुच्छाग्रे अवाकशिरसा कुण्डलीभूतदेयस्य ध्रुव उपकल्पितस्तस्य लाङ्गूले प्रजापतिरग्निरिन्द्रो धर्म इति पुच्छमूले धाता विधाता च कट्यां सप्तर्षया तस्य दक्षिणावर्तकुण्डलीभूतशरीरस्य यान उदगयनानि दक्षिणपार्श्वे तु नक्षत्राणि उपकल्पयन्ति दक्षिणायनानि तु सव्ये यथा शिशुमारस्य कुण्डला भोगसन्निवेशस्य पार्श्वयोरुभयोरपि अवयवाः समसंख्या भवन्ति। पृष्ठे त्वचि वीथि आकाशगङ्गा चोदरतः पुनर्वसु पुष्यौ दक्षिणवामयोः श्रोणयोरार्द्राश्लेषे च दक्षिणमावयोः पश्चिमयोः पादयोरभिजित उत्तराषाढे दक्षिणवामनयोर्नासिकयोर्यथासङ्ख्यं श्रवणपूर्वाषाढे दक्षिणवामयोर्लोचनयोर्धनिष्ठामूलं च
दक्षिणवामयोः करणयोर्मघादिन्यष्टनक्षत्राणि दक्षिणायनानि वामपार्श्वं युज्येत तथैव मृगशीर्षादीन उदगयनानि दक्षिणपार्श्वं प्रातिलोम्येन प्रयुज्येत सप्तभिषा ज्येष्ठे स्कन्धयोर्दक्षिणवामयोर्निषेध उत्तराहनावगस्तिरधराहनो यमो मुखेषु चाङ्गारका शनैश्चर उपस्थे बृहस्पतिः ककुदि वक्षस्यादित्यो हृदये नारायणो मनसि चन्द्रो नाभ्याम् उष्णा स्तनयोरश्विनौ बुधः प्राणापानयोर्राहुर्गले केतवः सर्वाङ्गेषु रोमसु सर्वे तारागणाः एतदुहैव भगवतो विष्णोर्सर्वदेवतामयं रूपमहरः सन्ध्यायां प्रयतो वाक्यतो निरीक्ष्यमाण उपतिष्ठेत नमो ज्योतिर्लोकाय कालायनाय निमिषां पतये महापुरुषाय धीमहीति ग्रहरक्षतारा मयादिदैवकं पापापहं मन्त्रकृतां त्रिकालं नमस्यतः स्मृतो वा त्रिकालं नश्येत तत्कालजमासु पापम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे शिशुकुमारसंस्थावर्णनं नाम त्रयोविंशोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ चतुर्विंशोऽध्यायः। श्रीशुकुवाच अधस्तात् सवितुर्योजनायुते भानुर्नक्षत्रे वच्चरतीत्येके यो सावमरत्वं गृहत्वं चालवत् भगवतनुकम्पया स्वयं सुरापसदः संहिकेयो यत्तदर्हस्तस्य तात जन्म कर्माणि चोपदिष्टाद्वक्ष्यामः यदतस्तरणेरमण्डलं प्रतपतस्तद्विस्तरतो योजनायुतमाचक्षते द्वादशसहस्रं सोमस्य त्रयोदशसहस्रं राहोर्यः परमणि तद्व्यवधानकृद्वैरानुबन्धा सूर्या चन्द्रमसा विधावति तन्निशम्योभयत्रापि भगवता रक्षणाय प्रयुक्तं सुदर्शनं नाम भागवतं दयितमस्त्रं तत्तेजसा दुर्विसह मुहुः परिवर्तमानव्यवस्थितो मुहूर्तं विद्विजमानस्य कितहृदयारादेव निवर्तते तदुपरागमिति वदन्ति लोकाः। ततोऽधस्ता सिद्धचरणा विद्याधराणां सदनानि तावन्मात्र एव ततो अधस्ताद्यक्षरक्षः पिशाचप्रेतभूतगणानां विहाराजिरमन्तरिक्षं यावद्वायुप्रभाति यावन्मेघा उपलभ्यन्ते ततो अधस्ताक्षतयोजनान्तरियं पृथिवी यावद्ध्वंसभासस्येन सुपर्णादया पतत्रिप्रवरा उत्पतन्तीति उपवर्णितं भूमिर्यथा सन्निवेशावस्थानम् वनेरप्यधस्तात् सप्तभुविरः एकैकशो युतान्तरेणायां विस्तारेणोक्लृप्ता अतलं वितलं सुतलं तलातलं महातलं रसातलं पातालमिति एतेषु हि विस्वर्गेषु स्वर्गाद्यप्यधिकामभोगैश्वर्यानन्दभूतिविभूतिभिः सुसमृद्ध भवनोद्याना क्रीडविहारेषु दैत्यदानवकाद्रवीया नित्यप्रमुदितानुरक्तकलत्र्या पत्यबन्धुसुहृदनुचराः गृहपतय ईश्वरादप्यप्रतिहतकामा मायाविनोदानि वसन्ति। एषु महाराजमयेन मायाविना विनिर्मिता पुरो नानामणिप्रवरप्रवेकविरचितविचित्रभवनप्राकार गोपुर सभा चैत्यचत्वारायतनादिभिः नागासुरमिथुनपारावत सुखसारिका किरणकृत्रिम भूमिभिर्विवरेश्वरग्रहोत्तमैः
समलङ्कृताश्चकाशति उद्यानानि चातितरां मय इन्द्रियान् दिवि कुसुमफलस्तवक सुभग किसलया वनतरुरुचिर बिटप बिटपिनां लताङ्गालिङ्गितानां श्रीभिः समिथुन विविध विहङ्गम जलाशयानामलं जलपूर्णानां झसकुलोल्लङ्घन क्षुभित नीरज कुमुद कुवलय कहलार नीलोत्पल लोहित शतपत्रादिवनेषु कृतनिकेतन नानामेकं विहारकुलमधुर विविधस्वानादिभिः इन्द्रियोत्सवैरमरलोकश्रियः मतिसहितानि यत्र हवावनभय महोरात्रादिभिः कालविभागैरुपलक्ष्यते यत्र हि महाहि प्रवरणशिरोमणयः सर्वं तमः प्रवादन्ते न वा एतेषु वसतां दिव्यौषधि रसरसायनान् पानस्नानादिभिरादयो व्याधयोः वलीफलितजरादयस्य देहवैरुण्यदौर्गन्ध्यस्वेदं क्लमग्लानिनिरतिवयो अवस्थाश्च भवन्ति न हि तेषां कल्याणां प्रभवति कुतश्चन मृत्युर्विना भगवत्तेजसश्चक्रापदेशात् यस्मिन् प्रविष्टे असुरवधूनां प्रायाः पुंसवनानि भयादेव स्रवन्ति पतन्ति च अथातले मयपुत्रोऽसुरो बलो निवसति येन वा ये सृष्टा षडवर्तिमार्या कस्यान्यादावपि माया विनोधारयन्ति यस्य चाजन्ममाणस्य मुखतस्त्रिया स्त्रीगणा उदपद्यन्त स्वैरिण्या कामिन्या पुंसल्य इति या वै विलायनं प्रविष्टं पुरुषं वृषेण हाटकाख्येन साधयित्वा स्वविलासावलोकनानुरागस्मितसंलापोपगुणादिभिः स्वैरं किल रमयन्ति यस्मिन् उपयुक्ते पुरुष ईश्वरोऽहं सिद्धोऽहम् इत्युक्ते महागजबलमात्मानाभिमन्यमानः कथ्यते मदान्ध इव ततो वधस्ताद्वितले हरो भगवान् हाटकेश्वरः स्वपार्षदभूतगणावृतः प्रजापति सर्गोपवृङ्गणाय भवो भवान्यः सा मिथुनीभूत आस्ते यतः प्रवृत्ताः सरितप्रवरा हाटकी नाम भवयो वीरेण यत्र चित्रभानुर्मतिरिस्वना समिध्यमान ओजसा पिबति तन्निष्ठयूतं हाटकाख्यं सुवर्णं भूषणेन सुरेन्द्रावरोधेषु पुरुषः सह पुरुषैः धारयन्ति तदोवधस्तात् सुतले उदारस्रवा पुण्डश्लोको विरोचनात्मजो बलिर्भगवता महेन्द्रस्य प्रियं चिकीर्षमाणेन तिथिर्लब्धकार्यो भूत्वा बटुवामनरूपेण पराक्षिप्तलोकत्रयो भगवत् अनुकम्पयैव पुनः प्रवेशित इन्द्राद्विस्य विद्यमानया सुसमृद्धया श्रियाभिजुष्टा स्वधर्मेणाराधया यंस्तमेव भगवन्तम् आराधनीयम् अपगतसाध्वस्य आस्ते अधुनापि नो एवैतत्साक्षात्कारो भूमिदानस्य यद् भगवत्यद्यशेषजीवनिकायानां जीवभूतात्मभूते परमात्मनि वासुदेवे तीर्थतमे पात्र उपपन्ने परया श्रद्धया परमादरं समाहितमनसा सम्प्रतिपादितस्य साक्षात् अपवर्गद्वारस्य यद्विलनिलयैश्वर्यं यस्य हवावच्छुतपतन प्रस्खलनादिषु विवशा
कृन्नामाभिगृह्णन् पुरुषः कर्मबन्धनं मञ्जसा विधुनोति यस्य हैव प्रतिवादनं मुमुक्षवो अन्यथैवोपलभन्ते तद्भक्तानामात्मतां सर्वेषामात्मन्यात्यात्मत्यैव न वै भगवान्नानुस्यानुजग्राहा यदुत पुनरात्मानुस्मृतिमोषणं मायामय भोगैश्वर्यमेवातनुतेति यद्भगवतान् अधिगतान्योपायेन याञ्चाक्षलेनापहृत सशरीरावेशितलोकत्रयो वरुणपाशस्य सम्प्रति मुक्तो गिरिधरयां चापविद्य इति होवाच नूनं बतायं भगवानर्थेषु न निष्णातो यो वसाविन्द्रो यस्य सचिवो मन्त्राय वृते एकान्ततो बृहस्पतिस्तमतिहाय स्वयम् उपेन्द्रणात्मानमया च तात्मनश्चाशिषो नो एव तद्दास्यमतिगम्भीरवयसः काल्यस्य मनमन्तरपरिवृत्तम् कियल्लोकत्रयमिदं यस्यानुदास्यमेवास्मत्पितामहः किल बभ्रे न तु स्वपित्रं यदुता कुतो भयं पदं दीयमानं भगवतः परमिति भगवतो परते खलु स्वपितरि तस्य महानुभावस्यानुपथं मृजितकषाया को वास्मद्विधा परहीण भगवत अनुग्रहा उपजिगमिषतीति तस्यानुचरितमुपरिष्टाद्विस्ततरिष्यते यस्य भगवान् स्वयम् अखिलजगद्गुरुर्नारायणोद्वारी गदापाणिरवतिष्ठे निजजनानुकम्पितहृदयो येनाङ्गुष्ठेन पदादशकन्धरो योजनायुतायुतं दिग्विजया उच्चाटिता ततो अधस्तात् तलातले मयो नाम दानवेन्द्रस्त्रिपुराधिपतिर्भगवता पुरारिणा त्रिलोकीशं चिकीर्षुणा निर्दग्धस्वपुरत्रयस्तत्प्रसादाल्लब्धपदो मायाविनामाचार्यो महादेवेन परिरक्षितो विगतसुदर्शनभयो महीयते ततो अधस्तान् महातले काद्रवेयाणां सर्पाणां नैकशिरसां क्रोधवशो नाम गणः कुहकतक्षककालीय सुषेणादिप्रधाना महाभोगवन्तः पतत्रिराजाधिपते पुरुषवाहादनवरतं द्विजमाना स्वकलात्रापत्यसुहृत्कुटुम्बसङ्गेन क्वचित् प्रमत्ता विहरन्ति ततो अधस्तादृशातले दैत्या दानवा पडयो नाम निमातकवचा कालेया हिरण्यपुरवासिन इति विविधप्रत्यनीका उपत्या महोजसा महासाहसिनो भगवतः सकललोकानुभावस्य हरेरेव तेजसा प्रतिहतबलावलेपा विलेशया इव वसन्ति एवैश्वरमहेन्द्रदूत्या वाग्भिर्मन्त्रवर्णाभिरिन्द्राद्विवत्ति ततो अधस्तात्पताले नागलोकपतयो वासुकी प्रमुखा शङ्खकुलिक महासङ्ख्येतुषेत धनञ्जय धृतराष्ट्रशङ्खचूडकम्बलास्वदर देवदत्त्या तयो महाभोगिनो महामर्षा निवसन्ति येषां हैवै 5,7,10,सहस्रशीर्षाणां फलासु विरचिता महामणयो रोचिष्णवा पातालविवरतिमिर्निकरं स्वरोचिषा विदमन्ति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पञ्चमस्कन्धे राहुवादिस्थितिर्बलस्वर्गमर्यादादिनिरूपणं नाम चतुर्विंशोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। श्रीमद्भागवते पंचमस्कन्धे अथ पंचविंशोऽध्यायः। श्रीशुकुवाच तस्य मूलदेशे 33,000,000 या वै कला भगवतस्तामसि सामाख्यातानन्त इति सात्वतीया दृष्टदृश्ययो सङ्कर्षणम् अहम् इत्यभिमानलक्षणं यं सङ्कर्षणम् इत्याचक्षते यस्येदं क्षितिमण्डलं भगवतो अनन्तमूर्ते
सहस्रशिरसैकस्मिन्नेव शीर्षाणि ध्रियमाणं सिद्धार्थ इव लक्ष्यते यस्य वा इदं कालेनोपसंजिहीर्षतो अमर्ष विरचित रुचिर भ्रमद भ्रोरन्तरेण सांकर्षणो नाम रुद्र एकादश व्यूहश्चक्रिशिखं शूलम् उद्यभयनुतिष्ठत् यस्याङ्घ्रे कमलयुगल अरुणविशदन नखमणिषण्डमण्डले स्वहिपतया सह सात्वतर्षभैरेकान्तः भक्तियोगेनावनमन्तः स्वदनानि परिस्फुरत् कुण्डलप्रभामण्डितगण्डस्थलाद्यानि अतिमनोहराणि प्रमुदितमनसा खलु विलोकयन्ति यस्यैव हि नागराजकुमारे आशिष आशासानाचार्य वङ्गवलय विलसित विशद विपुल धवल सुभग रुचिर भुजगरजस्तम्भेष्व गुरुचन्दन कुङ्कुम पङ्कानुलेपनावलिम्बमानास्तदभिर्मर्शनोन्मथित हृदय मकरध्वजावेश रुचिर ललित स्मिता तद अनुराग मद मुदित मद विगूर्णितारुण करुणावलोकनयन वदनारविन्दं स्रवीडं किल विलोकयन्ति सा एव भगवान् अनन्तो अनन्तगुणार्णवो आदिदेव उपसंहृतामर्षरोषवेगो लोकानां स्वस्त्यास्ते ध्यायमानासुरासुरो रगसिद्धगन्धर्वविद्याधर मुनिर्गणैरनवरतं मुदितविकृतविहुले लोचना सुललितमुखर्णिका अमृतेनाप्यामानं स्वपार्षदविविध यूथपतीन् परिम्लान राग नव तुलसिका मूद मध्वास्वेन माद्यन मधुकर व्रात मधुर गीत स्त्रियं वैजन्ती स्वाम वनमालां नीलवासा एककुण्डलो हलककुति कृद सुभग सुन्दर भुजो भगवान् माहेन्द्रो वाणेन्द्रैव काञ्चनी कक्षामुदारलीलो विभरति य एष एवम् अनुसृतो ध्यायमानो मुमुक्षुणामनादिकालकर्मवासनाग्रथीतमविद्यामयं हृदयग्रन्थिं सत्त्वरजस्तमोमये अन्तर्हृदयं गतयासु निर्विनन्ति तस्यानुभावान् भगवान् स्वयंभुवो नारदः सह तुम्बुरुणा सभायां ब्रह्मणा संश्लोकयामास उत्पत्तिस्थितिलयहेतवो वस्य कल्पा सत्त्वादा प्रकृतिगुणा यदीक्षयासन यद्रूपं ध्रुवमकृतं यदेकमात्मन् नानाथात् कथं हा वेद तस्य वर्त्मन् मूर्तिं नः पुरकृपया बभार सत्त्वं संशुद्धं सदसदितं विभाति यत्र यल्लीलामृगपतिराददेयनवद्यामादातुं स्वजनमना स्युदारवीर्या यन्नाम श्रुतमनुकीर्तयेदकस्मादार्तो वा यदि पतिता प्रलम्बनाद्वा हन्यन्तहं सपदि निर्णाम शेषमन्यं तं शेषाद भगवद् आश्रयेण मुमुक्षः मूर्धन्यर्पितमणुवत्सहस्रमूर्धो भूगोलं सगिरिसरित्समुद्रसत्त्वम् आनन्त्यादनिमितविक्रमस्य भूम्ना को वीर्याण्यादिगणयेत् संसृत्य जिह्वा एवं प्रभावो भगवान् अनन्तो दुरन्तवीरो वीर्योरुगुणानुभावः मूले रसाया स्थिते आत्मतन्त्रो यो लीलयाक्ष्मा स्थिते बिभर्ति एता हेवेयं नृभिरुपगन्तव्यागतयो यथा कर्म विनिर्मिता यथोपदेशं वर्णिता कामान् कामयमाने एतावतीह राजन पुंसा प्रवृत्तिलक्षणस्य धर्मस्य विपाकगतय उच्चावच्चा विषा यथा प्रश्नं व्याचख्ये किमन्यत् कथयामहीति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां पंचम स्कन्धे भूविवर
विद्युपवर्णनम नाम पंचोविंशोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ षड्विंशोऽध्यायः। राजोवाच महर्ष एतद्वैचित्रं लोकस्य कथमिति। ऋषिरुवाच त्रिगुणत्वात् कर्तुः श्रद्धया कर्मगतया पृथग्विधा सर्वा एव सर्वस्य तारतम्येन भवन्ति। अथेदानीं प्रतिषिद्धलक्षणस्य धर्मस्य तथैव कर्तुं श्रद्धया वैश्यादृश्यात् कर्मफलं विसदृशं भवति। यानादिविद्यया कृतकामानां तत्परिणामलक्षणा श्रुतयः सहस्रया प्रवृत्त्या तासां प्राचुर्येणानुवर्णयिष्यामः। राजोवाच नरकानां भगवन् किं देशविशेषाथवा बहिस्त्रिलोक्या आहोस्त्रिदन्तराल इति। ऋषिरुवाच अन्तराल एव त्रिजगत्यास्तु दिशि दक्षिणस्यामधस्ताद्भूमेरुपरिष्टाक्ष जलद्यस्यामग्निस्वा तादयः पितृगणाः दिशि स्वानां गोत्राणां परमेण समाधिना सत्ता एवाशिष आशासाना निवसन्ति। यत्र हवाओ भगवान् पितृराजो वैवस्वतः स्वविषयं प्रापितेषु स्वपुरुषैर्जन्तुषु सम्परेतेषु यथा कर्मावध्यं दोषामेवानुलङ्घित भगवक्षासनः सगणोदमं धारयति। तत्र हैकैर्नरकानेक विंशति गणयन्ति। अथ तान्ते राजानां रूपलक्षणतो अनुकर्मस्यामस्तामिस्रो अन्धतामिस्रो रौरवौ महारौरवौ कुम्भीपाका कालसूत्रमसिपत्रवनं सुकर्मुकमन्धकूपः कृमिभोजनः सन्दस्तप्त सूर्मि वज्रकण्टक शाल्मली वैतरणी भूयोधः प्राणरोधो विशसनं लालाभक्षा सारमेयादनमवीचीर्यः पानमिति। किञ्चिच्छारकर्दमो रक्षो गणभोजनः शूलप्रोतो दन्दशूको अवटनिरोधनः पर्यावर्तनः शुचिमुखम् इत्यष्टाविंशतिर्नरका विविधयातना भूमयः। तत्रयस्तु परिवृत्तापत्यकलत्रयाण्यपहरति स हि कालपाशबद्धौ यमपुरुषैरतिभयानकैस्तामिस्त्रे नरके बलान्यापात्यते। अनशनान उद्पान दण्डताडन सन्तर्जनादिभिर्यातनाभिर्यात्यानो जन्तुर्यत् कल्मलमासादित एकदैव मूर्छयाम् उपयाति तामिस्रप्राये एवान्धतामिस्रे यस्तु वञ्चयित्वा पुरुषं दारादीन उपयुङ्क्ते। यत्र शरीरे निपात्यमानो यातनास्थो वेदनया नष्टं मतिर्नष्टदृशिष्ट भवति यथा वनस्पतिर्वृश्यमानं मूलस्तस्मादन्ततामिश्रं तम उपदिशन्ति। यस्त्विवा एतदमिति ममेदम् इति भूतद्रोहेण केवलं स्वकुटुम्बेवानुदिनं प्रपुष्णाति सा तद्दिः विहाय स्वमेव तदशुभेन रौरवे निपतति। ये तुह्य यथैवामुना विहिंसिता जन्तवः परत्र यमयातना उपगता एव रूरवो भूत्वा तथा तमेव विहसन्ति। तस्माद्रौरो मित्वाहुरुरिति सर्पादति क्रूरसत्त्वस्यापदेशा एवं एव महारौरवौ यत्र निपतितं पुरुषं क्रव्याद्यानां रूरवस्तं क्रव्येण घातयन्ति या केवलं देहम्बरः। यस्त्विवा उग्रा पशून पक्षिणो वा प्राणता उपरन्दयति तमुपकरणं पुरुषादयरपि विगर्हितं मूत्रं यमानुचरा कुम्भीपाके तप्ततैले उपरन्दयन्ति। यस्त्वि पितृविप्रब्रह्मदृक्सा कालसूत्रसंज्ञके नरके आयुधयोजनपरिमण्डले ताम्रमये तप्तखले उपर्यदस्तान्यर्काभ्यामति तप्यमाने अभिनिवेशिता क्षुत्पिपासाभ्या च दह्यमानान्वन्तर्
दह्यमानान्तर्बहिः शरीरास्ते शेते चेष्टते अवतिष्ठति परिधावति च यामान्ति पशु रोमाणि तावद्वर्षसहस्राणि यस्त्विह वै निजवेद पथादनापद्यपगतः पाखण्डं चोपगतस्तमसि पत्रवनं प्रवेश्य कषया प्रहरन्ति तद्रहासावितस्ततो धावमान उभयतो धारैस्तालवनासि पत्रैर्छिद्यमान सर्वाङ्गोः हतोऽस्मीति परमया वेदनया मूर्छिता पदे पदे निपतति स्वधर्मः पाखण्डानुगतं फलं भुङ्क्ते यस्त्वि वै राजा राजपुरुषो वा अदण्डे दण्डं प्रणयति ब्राह्मणे वा शरीरदण्डं सा पापीयान्नरके अमुत्रे शूकरमुखे निपतति तत्रातिबलैर्विनिप्स्य माणावयो यथैवेहे क्षुखण्ड आर्तस्वरेण स्वनयन क्वचिन् मूर्छिता कस्मल उपगतो यथैवेहा दृष्टदोषाः उपरुद्धाः यष्टि वै भूतानामीश्वरोपकल्पितवृत्तीनां विविक्तपरव्यथानां स्वयं पुरुषोपकल्पितवृत्ति विविक्तपरव्यथो व्यथानां चरति सः परत्रान्धकूपे तदविद्रोहेण निपतति तत्र ह्यौषो तैर्जन्तुभिर्पशुमृगपक्षि सरीसृपैर्मशकयुकामत्कुणमक्षिकादिभिर्ये चाभिदृग्धास्तैः सर्वतो अभिद्रूयमाणस्तमसि विहत निन्द्रा निर्वृता लब्धावस्थानः परिक्रामति यथा कुशरीरे जीवः यद्विवा असंविभज्य स्नाति यत् किञ्चिन् उपनतमनि निर्मित पंचयज्ञो वाय संस्तुता सह परत्र क्रमिभोजने नरकाधमे निपतति तत्र शतसहस्रयोजने क्रमिकुण्डे क्रमिभूता स्वयं क्रमिभिरेव भक्ष्यमाणः क्रमिभोजनो यावदद् प्रत्याप्रहुतादो अनिर्वेशमात्मानः यातयते यस्त्वि वैस्तेन बलदाद्वा हिरण्यरत्नादीन् ब्राह्मणस्यावहपरहत्नेयस्य वानापदि पुरुषस्तमुप्रत्यराजन् यमपुरुषः अयस्मयैरग्निपिण्डैः सन्दस्तैस्त्वचि निष्कुशन्ति यद्वि वा अगम्याः स्त्रियगम्य वा पुरुषं योषिद अभिगच्छति तावमुत्र कषया ताडयन्त्यस्तिग्मया शोर्म्या लोहमया पुरुषम् आलिङ्गयन्ति स्त्रियं सा पुरुषरूपया शोर्म्या यस्त्वि वै सर्वाभिगमस्तमुपुत्रनिरये वर्तमानं वज्रकण्टकशाल्मलीरारोप्य निष्कर्षन्ति ये त्वि वै राजन्यः राजपुरुषा वा अपाखण्ड्या धर्मसेतून् भिन्दन्ति ते सम्परत्तेय वैतरण्याः निपतन्ति भिन्नमर्यादास्तस्याः निरयपरिखा भूतायां नद्यां यादो गणैस्ततो भक्ष्यमाणा आत्मनः वियुच्यमानाश्चाश्वभिरुह्यमानां स्वागेन कर्मपाकाम् अनुस्मरन्तो विडमूत्रपूयशोणित केशनखादिस्थमेदो मांस सावाहिन्याम् उपतन्प्यन्ते एति वै वृषलीपतयो नष्टशौचाचारनियम आस्त्यक्तलज्जाः पशुचर्यां चरन्ति ते चापि प्रेत्य पूय विणमूत्रश्लेममलापूर्णार्णवे निपतन्ति तदेवातिबिभत्सितमश्नन्ति ये त्वि वै स्वगर्दभपतयो ब्रह्मणादयो मृगया विहारा अतीर्थेषां मृगान् निघ्नन्ति तानापि सम्परितालङ्क्ष्य भूतान् यमपुरुषा ईशुभिर्विद्यन्ति ये
त्विहि वै दाम्भिका दम्भयज्ञेषु पशून् विशसन्ति तानम् उस्मिश्लोके वससै नरके पतितान्निरयपतयोः यातयित्वा विशसन्ति। यस्ते वै सवर्णाः भार्यां द्विजोरेतः पाययति काममोहितस्तं पापकृतमुत्रकृतकुल्यायां पातयित्वा रेतः समपाययन्ति। ये त्विहि वै दस्यो अग्निदा गरदा ग्रामान् सार्थान् वा विलुपन्ति राजानो राजभटाः वा तांशापि परित्ते यमदूताः वज्रदंष्ट्राः श्वानाः सप्तशतानि विंशतिश्च सर्वंसं खादन्ति। यस्त्विहि वा अनृतं वदन्ति साक्ष्ये द्रव्यविनिमये दाने वा कथयेंश्चित् वै प्रेत्य नरके अवीचमध्यदा शिरः निरवकाशे योजनसत्त्वक्षायाद् गिरिमूर्धा सम्पाद्यते यत्र जलमिव स्थलमस्पृष्टम् अभासते तद्विषीमतिलशो विशीर्यमाण शरीरो न म्रियमाणः पुनरारोपितो निपतति। यस्त्वि वै विप्रो राजन्यो वैश्यो वा सोमपीतस्तत्कलत्रं वा सुरामृतस्थोऽपि वा पिबति प्रमादतस्तेषां नीतामुरसि पदाक्रम्यास्ये महिन्ना ध्रुवमाणं कार्यसं निशिष्यन्ति। अथ च यस्त्वि वा आत्मसंभावनेन स्वयं धमो जन्म तपो विद्याचार वर्णाश्रमवतो वरीयसो न बहुमन्येत सामृतक इव मृत्वाचार कर्दमे निरेवागशिरा निपातितो दुरन्ता यातना हृष्णुते। ये त्वे वा पुरुषा पुरुष मेधेन यजन्ति यास स्त्रियो नृपसून् खादन्ति तांसि ते पशवा इव नियता यमसदने यातयन्तो रक्षो गणाः सौनिका इव स्वधीति नावदाश्रिक पिबन्ति नृत्यन्ति च गायन्ति च हर्षमाणा यथेह पुरुषादाः। ये त्विहि वा अनागशोऽरण्ये ग्रामे वा वैश्रम्यकैरुपसृतानुपविश्रम्भ्य जिजीवसून् शूलसूत्रादिषुप्रोतान् क्रीडनतया यातयन्ति तेऽपि च प्रेत्य यमयातनासु शूलादिषु प्रोतात्माना क्षुद्भुङ्ग्या चाव्यता कङ्कवटादिविच्छेतस्तस्तिग्मतुण्डैराहन्यमाना आत्मसमलं स्मरन्ति। ये त्वि वै भूतान्युद्विजयन्ति नरा उल्बणस्वभावा यथा दन्दशूकास्तेऽपि प्रेत्य नरके दन्दशूकाख्ये निपतन्ति। यत्र नृपदन्दशूकाः पञ्चमुखाः सप्तमुखाः उपसृत्य ग्रसन्ति यथा विलेशयान्। ये त्वि वा अन्धावटकुशूलु गुहादिषु भूतानि निरुधन्ति तथामुत्र तेषेषोपवेशसगरेण महिम्ना धूमेन निरुधन्ति। यस्त्वि वा आतिथि नभ्यागतान् वा गृहपतिरसकृद उपगतं मन्युर्दिदक्षुरिव पापेन चक्षुषा निरीक्षते तस्य चापि निरये पापदृष्टे रक्षणे वज्रतुण्डो गृधा कङ्ककाकवटादयः प्रहस्योरुबलाद् उत्पाटयन्ति। यस्त्वि वा आढ्याविमति अहङ्कृतिस्तिर्यक्प्रेक्षणः सर्वतो अभिविशङ्की अर्थव्यसनानाशचिन्तया परिशुष्यमाण हृदयवदनो निर्वृत्तम् अनवगतो गृह इवार्थम् अभिरक्षति सः चापि प्रेत्य तदुत्पादनोत्कर्षणसंरक्षणसमलग्रहा सूचीमुखे नरके निपतति यत्र हावितग्रहं पापपुरुषं धर्मराजपुरुषा वायकाः इव सर्वतो अङ्गेषु सूत्रैः परिवयन्ति। एवं विधा नरका यमालये सन्ति शतशः सहस्रशतेषु सर्वेषु च सर्व एवाधर्मवर्धिनो ये केचिदोहितो अनुदिताश्चावनिपतते पर्यायेण विशन्ति तदैव धर्मानुवर्तिन इतरत्र इह तु
पुनर्भवेत उभय शेषाभ्यां निवसन्ति निर्वृत्तिलक्षणमार्ग आदावेव व्याख्यायतः एता वानेवाण्डकोशो यच्चतुर्दशधा पुराणेषु विकल्पित उपगीयते यद्भगवतो नारायण साक्षान्महापुरुषस्य स्थविष्टं रूपम् आत्ममायागुणमयम् अनुवर्णितमादृता पठति शृणोत्र श्रावयति सा उपगेयं भगवता परमात्मनो ग्राह्यमपि श्रद्धा भक्ति विशुद्धबुद्धिर्वेद श्रुत्वा स्थूलं तथा सूक्ष्मं रूपं भगवतो यति स्थूले निर्जितमात्मानं शनैः सूक्ष्मं धिया नयेदिति भूद्वीपवर्षसरिदृनभः समुद्रपातालादि नरकभा गणलोकसंस्था गीता मया तव नृपाद्भुतम् ईश्वरस्य स्थूलं वपु सकलजीवनिकाय धाम। इति श्रीमद्भागवते महापुराणे वैशाखिक्यामष्टादशसाहस्रां पारमहंस्यां संहितायां पंचमस्कन्धे नरकानुवर्णनं नाम षड्विंशोऽध्यायः। बोली वृंदावन बिहारी लाल जी की जय। इति पंचम स्कंध। हरि ओम तत्सत हरि ओम तत्सत। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महापुराणं षष्ठः स्कन्धः। अथ प्रथमोऽध्यायः। राजोवाच निवृत्तिमार्गः कथितादौ भगवता यथा क्रमयोगोपलब्धेन ब्रह्मणा यद् संस्कृति प्रवृत्तिलक्षणश्चैव त्रयगुण्य विषयो मुने यो वसावलीन प्रकृतिर्गुणसर्गः पुनः पुनः अधर्मलक्षणा नाना नरकाश्चानुवर्णिताः मन्वन्तरस्य व्याख्याता आद्या स्वायम्भुवो यतः प्रियवृत्तोत्तानपदोर्वंशचरितानि च दीपवर्षसमुद्राद्रीन् उद्यानवनस्पतीन् धरामण्डलसंस्थानं भागलक्षणमानतः ज्योतिषां विवरणां चायथेदं सृजद्विभु अधुनेव महाभाग यथैव नरकान्नरः नानुग्रयात्तन्मे व्याख्यायितुं अर्हसि। श्रीशुकुवाच न चेदिहैवापचितं यथांसः कृतस्य कुर्यान्मनुयुक्तिपाणिभिः ध्रुवं स वै प्रेत्य नरकानुपैति ये कीर्तिता मे भगवतस्तिग्मयातनाः तस्मात् पुरैवास्वीय पाप निष्कृतौ यतेद मृत्योर्विपद्यात् तथात्मना दोषस्य दृष्ट्वा गुरुलाघवं तत् यथा विशक्य चिकित्सेत रुजां निदानविदराजोवाच दृश्यसुताभ्यां यत् पापं जानन्यप्यात्मनो मनोहितं करोति भूया विवशा प्रायश्चित्तमतो कथं क्वचिन्निवर्तते अभद्रात् क्वचिच्चरति तत्पुनः प्रायश्चित्तमतो अपार्थं मन्ये कुञ्चरि शौचवत्। श्रीशुकुवाच कर्मणा कर्मनिर्हारो सह्यान्ति कैष्यते अधिकारित्वात् प्रायश्चितं विमर्शनं नाश्नतः पथ्यमेवान्नं व्याधयो अभिभवन्ति एवं नियमं कृतार्जुनः शनैः क्षेमाय कल्पते तपसा ब्रह्मचर्येण समेन च दमेन च त्यागेन सत्यशौचाभ्यां यमेन नियमेन च देहवाग्बुद्धिजं धीरा धर्मज्ञा श्रद्धान्विताः क्षिप्यन्त्यघं महादपि वेणुगुल्मम् इवानला केचित् केवलया भक्त्या वासुदेवपरायणाः अघं धुनुमस्तिकाश्रयनिहारम् इव भास्करा न तथा ह्यगवघान राजन् पूयेत तप आदिभिः यथा कृष्णार्पितप्राणस्तत्पुरुषनिसेवया
सद्ध्रानि चोह्यं लोके पन्था सेमो कुतो भयः सुशीला साधवो यत्र नारायणपरायणाः प्रायश्चित्तानि चीर्णानि नारायणपराङ्मुखं निष्पुनन्ति राजेन्द्रसुराकुम्भं युवापगाः सकृन्मनः कृष्णं पदारविन्दयोर्निर्वेशितं तद्गुणरागियैरिः न ते यमं पाशवृतस्य तद्भटान् स्वप्ने विपश्यन्ति चिरनिष्कृताः अत्र चोदाहरन्तीमम् इतिहासं पुरातनं दूतानां विष्णुयमयोः संवादस्तं निमोद मे कानकुब्जे द्विजः कश्चिदासीत् पतिरजामिलः नाम्ना नष्टसदाचारो दास्याः संसर्गदूषिताः बन्धच्छकैतवशौर्योर्गर्हितां वृत्तिमास्थितः बृहत्कुटुम्बं शुचिर्यातयामास देहिनः एवं निवसतस्तस्य लालयानस्य तत्सुतान् कालोऽवत्यगान् महान् राजन् अष्टाशीत्यायुषः समः तस्य प्रवशयः पुत्रा दश तेषां तु योऽवमः बालो नारायणो नाम्ना पित्रोश्च दयितो वृषं सबध्यहृदयस्तस्मिन् अर्वके कलभाषिणी निरीक्षमाणस्तल्लीलामुदे जरठो वृषं भुजाना प्रपिबन् खादन् बालकस्येष्नियन्त्रितः भोजयन् पाययन् मूढो न वेदागतमन्तकं स एवं वर्तमानोऽज्ञो मृत्युकालोपस्थिते मतिं चकारतने बाले नारायणाह्रिवे सपाशहंस्तांस्त्रि दृष्ट्वा पुरुषान् वृषदारुणान् वक्रतुण्डान् रुद्धरोम्णम् आत्मानं नेतुमागतान् दूरे क्रीडनकासक्तं पुत्रं नारायणाह्वयम् आप्लावितेन स्वरेणोच्चैराजुहावाकुलेन्द्रियः निशम्यम्रियमाणस्य ब्रुवतो हरिकीर्तनं भर्तृनाम महाराज पार्षदासापतन् विकर्षतो अन्तर्हृदयादासीपतिं जामिलं यं प्रेष्यान् विष्णुदूता वारयामासुरोजसा ऊचुर्निषेधितास्तांस्ते वैवस्वतपुरःसराः के यूयं प्रतिषेधारो धर्मराजस्य शासनं कस्य वा कुत आयाता कस्मादस्य निषेधथ किं देवा उपदेवा वा यूयं किं सिद्धसत्तमः सर्वे पद्मपलाक्षाक्षा पीतकौशेयवाससः किरीटिनः कुण्डलिनो लसत्पुष्करं मालिनः सर्वेषा नूतनवयसा सर्वे चारुचतुर्भुजाः धनुर्निसङ्गासि गदा शङ्खचक्राम्बुजश्रिया दिशो वित्तिमिरालोका कुर्वन्ता स्वेन रोचिषा किमर्थं धर्मपालस्य किङ्गिरान्नो निषेधथ श्रीशुकुवाच यद्युक्ते यमदूतैर्वासुदेवोक्तकारिणः तान् मृत्युचो प्रहस्येदं मेह निर्यादया गिराः विष्णुदूतावुषुः यूयं वै धर्मराजस्य यदि निर्देशकारिणः ब्रूतं धर्मस्य नस्तत्त्वं यच्च धर्मस्य लक्षणं कथस्विद्रियते दण्डः किं वाप्स्यस्थानभिईप्सितं दण्ड्यः किं कारिणः सर्वे आहोस्त्विक्कतिचिन्नृणां यमदूतावुचुः वेदप्रणहितो धर्मो ह्यः धर्मस्तद्विपर्ययः वेदो नारायणः साक्षात् स्वयंभूरिति शुश्रूषम् येन स्वाधान्यमी भावा रजा सत्त्वतमोमयाः गुणनाम क्रियारूपरिभाव्यन्ते यथा तथं सूर्योऽग्निकं मरुद्गावः सोमा सन्ध्याहनिदिशः कंको कालो धर्मिति हेते दैह्यस्य साक्षिणा एतैर्धर्मो विज्ञातस्थानं दण्डस्य युज्यते सर्वे कर्मानुरोधेन दण्डमर्हन्ति कारिणः सम्भवन्ति भद्राणि विपरीतानि चानघाः
कारिणां गुणसङ्गोऽस्ति देहमानन्यः कर्मकृत येन यावान् यथा धर्मो धर्मो वेह समीहितः स एव तत्फलं भुङ्क्ते तथा तावदमुत्र वेह यथेह तेह प्रवरास्त्रैविध्यम् उपलभ्यते भूतेषु गुणवैचित्र्या यत्तथा यत्रानुमीयते वर्तमानोऽन्यो कालो गुणाभिज्ञापको यथा एवं जन्मानयोरेतद्धर्माधर्मनिदर्शनं मन्यस्यैव पुरे देवा पूर्वरूपं विपश्यति अनुमीमांसते पूर्वं मनसा भगवानजः यज्ञा यथाज्ञस्तमसा युक्तोपास्ते व्यक्तमेव हि न वेद पूर्वमपरं नष्टजन्मस्मृतिस्तथा पञ्चभिः कुरुते स्वार्थान् पञ्चवेदात् पञ्चभिः एकस्तु षोडशेन तेन स्वयं सप्तदशोऽश्नुते तथेतद् षोडशकलं लिङ्गं शक्तित्रयं महत् दत्ते अनुसंसृतिः पुंसीर्हर्षशोकभयार्दिदां देयज्ञो अजित षड्वर्गो नेक्षन् कर्माणि कार्यते कोशकारैवात्मानं कर्मणाक्षादमुह्यति न हि कश्चित् क्षणमपि जातो तिष्ठत् कर्मकृत कार्यते ह्यवशः कर्म गुणैः स्वाभाविकैर्बलात् लब्ध्वा निमित्तव्यक्तं व्यक्त्याव्यक्तं भवत्युत यथा योनि यथा बीजं स्वभावेन बलीयसा येष प्रकृतिसङ्गेन पुरुषस्य विपर्ययासीत् स एव न चिरादीशसङ्गाद्विलीयते अयं हि श्रुतसम्पन्नशीलवृत्तिगुणालयः धृतव्रतो मृदुर्दान्तः सत्यवान् मन्त्रविच्छुचिः गुर्वन्त्यथिर्वृद्धानां शुश्रूषुरनिहङ्कृताः सर्वभूतसुरसाधुर्मितमागनसूयका एकदासौ वनं याता प्रीतसन्देशकृद्विजः आदाय तथावृत्ता फलपुष्पसमित्कुशान् ददर्श कामिनं कञ्चित् क्षुद्रं सा भुजिष्यया पीत्वा सा मधुमैरेयं मदाघूर्णितनेत्रया मत्तया विस्लतनिव्याव्यपेतं निरपप्रतं क्रीडन्तम् अनुगायन्तं हसन्तं अनयान्तिके दृष्ट्वां तां कामलिप्तेन बाहुना परिरम्भितां जगाम रक्ष्यवशं सहसैव विमोहिता अस्तमयनात्मानमात्मानं यावत् सत्त्वं स्थाश्रुतं न सशाक समाधातुं मनो मदनवेपितं तस्मिन्निमित्तस्मरव्याजग्रहस्थो विचेतना तामेव मनसा ध्यायन् स्वधर्माद्विरामः तामेव तोषयामास पितॄणार्थेन यावता ग्राम्यैर्मनोरमे कामै प्रसीदेत यथा तथा विप्रां स्वभार्यां प्रौढां कुले महति लम्भितां विससर्जाचिरात् पापा स्वैरिण्यापाङ्गविदधीः यतस्ततश्चोपनिन्ये न्यायतो अन्यायतो धनं बभारस्याः कुटुम्बिन्याः कुटुम्बं मन्दधीरयम् यदसौ शास्त्रमुल्लङ्घ्य स्वैरचार्यार्गर्हितः अवर्तर्त चिरं कालं अघायुरसुचिर्मलात् ततैनं दण्डपाशे सकाशं प्रतिकिल्बिषं नेष्यामो कृतनिर्वेशं यत्र दण्डेन शुध्यति इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिलोपाख्याने प्रथमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। अथ द्वितीयोऽध्यायः। श्री शुक उवाच एवं ते भगवद्दूता यं दूता विभाषितम् उपधार्यार्थतान् राजन् प्रत्याहुर्नयकोविदाः। विष्णुदूतः ऊचु अहो कृष्टं धर्मदृशां धर्मास्पते सभां यत्रा दण्डेषु पापेषु दण्डो यैर्धीयते वृथा प्रजानां पितरो ये च शास्तारा साधवा समाः यति शास्त्रेषु वैषम्यं कमयान्ति शरणं प्रजाः यद्याचरति श्रेया
नितरस्तद्धीयते स यत्प्रमाणं कुरुते लोकस्तदनुवर्तते यस्याङ्के शिराधाय लोकस्य कृतिनिर्वृतः स्वयं धर्मं वा न हि वेद यथा पशु सा कथं निर्पितात्मानं कृतं मैत्रं ह्यचेतनं विश्रम्यणीयो भूतानां संगृणो द्रोग्धुर्मर्हति अयं हि कृतनिर्वेशो जन्मकोट्यंसामपि यद्व्याजहारविवशो नाम स्वस्त्यनं हरेः एतेनैव हेगुणोऽस्य कृतं स्यादघनिष्कृतं यदा नारायणायेति जगात् चतुरक्षरं स्तेनासुरापो मित्रदुग्धब्रह्मा गुरुक्तगल्पगः स्त्रीराजपितृगोहन्ता ये चापातकिनो परे सर्वेषामप्यघवतामिदमेव सुनिष्कृतं नाम व्याहरणं विष्णोर्यत् तद्विषयामतिः नानिष्कृतैरुदितैर्ब्रह्मवादिभिस्तथा विशुद्ध्यत्यगवान् व्रतादिभिः यथा हरिणामपदैरुदाहृतैस्तदुत्तमश्लोकगुणोपलम्बकं नैकान्तिकं तद्विकृतेऽपि निष्कृते मनः पुनर्धावति चेत् सत्पथे तत्कर्मनिर्हारमभिस्मितां हरे गुणानुवादः खलु सत्त्वभावनः अथैनं मापनयत् कृताशेषाघनिष्कृतं यदशौ भगवन्नाम म्रियमाणः समगृहीत साङ्क्तेयं पारिहास्यं वास्तोभ्यं हेलनमेव वा वैकुण्ठनाम ग्रहणं शेषागहरं विदो पतितः स्खलितो भग्नः सन्दस्तप्त आहतः हरिरित्येव सेनाः पुमानार्हति यातनां गुरूणां च लघूनां च गुरूणि च लघूनि च प्रायश्चित्तानि पापानां ज्ञात्योक्तानि महर्षिभिः तैस्तान्यघानि पूज्यन्ते जपादिभिः नाधर्मजं तद्दृढं तदपि साङ्घ्रिसेवया अज्ञानादथवा ज्ञानादुत्तमश्लोकनाम यत् सङ्कीर्तितमघं पुंसो दहेदेदो यथा नला यथागतं वीर्यतमुपयुक्तं यदृक्षया अजानतो अप्यात्मगुणं कुर्यान् मन्त्रोऽपि उदाहृता श्रीशुकुवाच तैवं सुविनिर्णीयं धर्मं भागवतं नृप तं याम्यपाशान्निर्मुच्य विप्रं मृत्योर्मुमुश्चन इति प्रत्युदिता याम्या दूताया त्वायमान्तिके यमराज्ञे यथा सर्वम् आचक्षुरिन्दमः द्विजः पाशाद्विनिर्मुक्तो गतिभिः प्रकृतिं गतः ववन्दे शिरसा विष्णो किङ्करान् दर्शनोत्सवा तं विवक्षुमभिप्रेत्य महापुरुषकिङ्किराः सहसा पश्यतस्तस्य तत्रान्तरदधिरे नघ अजामिलोऽप्यथा कर्ण्यं दूतानां यं कृष्णयोः धर्मं भागवतं शुद्धं त्रैविध्यं च गुणाश्रयं भक्तिमान् भगवत्यासु महात्मश्रवणाद्धरे अनुतापो महानासीत् स्मरतो शुभमात्मना अहो मे परमं कष्टं भूतविजिदात्मना येन विप्लावितं ब्रह्मवृषल्यां जायतात्मनः दिग्मां विगरितं सद्भिर्दुष्कृतं कुलकज्जलं हित्वा बालां सतीं योऽहं सुरापां सतीमगां वृद्धावनाथो पितरौ नान्यबन्धु तपस्विनौ अहो मायाधुनो त्यक्त्वा कृतज्ञेन नीचवत्सोऽहं व्यक्तं पतिष्यामि नरके वृषदारुणे धर्मज्ञा कामिनो यत्र विन्दन्ति यमयातनाः किमिदं स्वप्न आहोस्वित् साक्षाद्दृष्टमिदाद्भुतं क्वयाता अद्य ते ये मां व्यकर्षन् पाशपाणयः
अथ ते क्वा गता सिद्धाश्चत्वारश्चारुदर्शनाः भयमोचनीयमानं वध्यापाशैरधो भुवा अथापि मे दुर्भगस्य विबुधोत्तमदर्शने भवितव्यं मङ्गलेन येनात्मा मे प्रसीदति अन्यथा म्रियमाणस्य न शुचिर्विसलीपते वैकुण्ठनाम ग्रहणं जीवा वक्तुं विहारहर्हति क्वचाहं कित्वा पापो ब्रह्मग्नो निरपत्रपः क्वच नारायणेत तद् भगवन्नाम मङ्गलं सोऽहं तथा यतिष्यामि यतचितेन्द्रियानिलः यथा न भूयात्मानमन्धे तमसि मज्जये विमुच्य तमिमं बन्धं विद्याकामकर्मजं सर्वभूतसृहन् शान्तो मैत्रः करुण आत्मवान् मोचये ग्रस्तमात्मानं योषयन्मयात्माया विक्रीडितो ययैवाहं क्रीडामृगैवाधमा ममाहम् इति देहादौ हित्वामित्यार्थधीर्मतिम् धास्ये मनो भगवती शुद्धं तत्कीर्तनादिभिः श्रीशुकुवाच इति जातो सुनिर्वेदः क्षणसङ्गेन साधुषु गङ्गाद्वारमुयेयाय मुक्तसर्वानुबन्धनः ततस्मिन् देवसदनन् आसीन योगम् आश्रितः प्रत्याहृतेन्द्रियग्रामो युयोजमनयात्मनि ततो गुणेभ्यात्मानं वियुज्यात्मसमाधिना युजे भगवद्धाम्नि ब्रह्मण्युभवात्मनि यैर्हुयो पारतधीस्तस्मिन्निन्द्राक्षीत् पुरुषान् पुरः उपलभ्योपलब्धान् प्राग्ववन्दे शिरसा द्विजा हित्वा कलेवरं तीर्थे गङ्गायां तरसानादनु सद्यास्वरूपे जगृहे भगवत्पार्श्ववर्तिनां साकं विहाय सा विप्रो महापुरुष किङ्किरैः हैमं विमानमारुह्य ययौ यत्र श्रियः पतिः एवं सा विप्लावित सर्वधर्मा दास्याः पतिपतितो गर्यकर्मणा निपात्यमानो निरेहतव्रता सद्यो विमुक्तो भगवान् नाम गृह्णन् नात्तः परं कर्म विनिबन्धुकृन्तनं मुमुक्षतां तीर्थपदानुकीर्तनात् न यत्पुनः कर्मसु सज्जते मनो रजस्तमोऽभ्याकलिलं ततोऽन्यथा स एवं परमं गुह्यम् इतिहासं मघापहं शृणुया श्रद्धायुक्तो यञ्च भक्त्यानुकीर्तयेत् न वै सा नरकं याति नेक्षितो यमकिङ्किरैः यद्यपि मङ्गलो मर्तो विष्णुलोके महीयते म्रियमाणो हरिर्नाम गृह्णन् पुत्रोपचारितम् अजामिलोऽप्यगाद्धाम किं पुनः श्रद्धया गृह्णन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे अजामिलोपाख्याने द्वितीयोऽध्यायः वृन्दावन बिहारी लाल जी की जय। अथ तृतीयोऽध्यायः राजोवाच निशम्य देवासवटोपवर्णितं प्रत्याह किं तान् प्रति धर्मराजः एवं हताज्ञो विहतान् मुरारे नैर्दिश्य कर्णस्य वशे जनोऽयं यमस्य देवस्य न दण्डभङ्गः कुतस्य नरसे श्रुतपूर्वयासीत् एतन्मुने वृंशति लोकसंशयं न हि त्वदन्य इति मे विनिश्चितं। श्रीशुकुवाच भगवत्पुरुषैराजन्याम्या प्रतिहतोद्यमाः पतिविज्ञापयामासुर्यं संयमनीपतिम् यमदूताऊचु कति सन्ति शास्तारो जीवलोकस्य वै प्रभो तैरुद्यं कुर्वतः कर्मफलाभिव्यक्तिहेतवः यदि श्रीर्बहवो लोके शास्तारो दण्डधारिणः कस्य स्वातां न वा कस्य अमृतमेव वा किन्तु शास्त्रबहुत्वे स्याद् बहूनां हि कर्मिणां शास्त्रत्वपसारो हि यथा मण्डलवर्तिनाम् अतस्त्वमेको भूतानां
शेश्वराणामधीश्वरः शास्ता दण्डधरो नृणां शुभाशु विवेचना तस्य ते वीतो दण्डो न लोके वर्तते अधुना चतुर्भिरद्भुतैः सिद्धैराज्ञा ते विप्रलम्बिता नियमानं तवादेशादस्माद्भिर्यातना गृहान् विमोचयन् पातकिनं छित्त्वा प्रासान् प्रसहीते तांस्ते वेदुमिच्छामो यदि यो न मन्यसे समं नारायणेत्तमिते मां भैरित्यायुर्दूतं श्रीशुकुवाच इति देवासा पृष्टा प्रजा संयमनो यमः प्रीता स्वदूतान् प्रत्याह स्मरन् पादाम्बुजं हरेयस्यमुवाच परो मदन्यो जगतस्थुषश्च ओतं प्रोतं पडवद्यत्र विश्वं यदंसतोऽवस्य स्थितजन्मना सा नस्योदवत यस्य वशे च लोकाः यो नामभिर्वाचि जन्नानि जायां बध्नाति तन्त्यानमिव्यादामि विर्गा यस्मै बलिं तमिमे नाम कर्मन्निबन्धबन्धाश्च किता वहन्ति अहं महेन्द्रो निरतिर्पशेता सोमोऽग्निरीशा पवनोऽर्कविरञ्ची आदित्यविश्वे वसुषोऽथ साध्या मरुद्गणारुद्गणा शशिद्धा अन्ये च ये विस्रसजो मरेशा भृगवादयोस्पृश्य रजस्तमस्का यस्य हितं न विदुस्पृष्टमाया सत्त्वप्रधाना अपि कीततुन्ये यं वै न गोभिर्मनुषासुभिर्वा हृद्या गिरा वा सुभृतो विचक्षते आत्मानयन्तर्हृदि सन्तमात्मनां चक्षुर्यथैवाकृतयस्ततः परं तस्यात्मन्त्रस्य हरिरेधिषु तु परस्य मायाधिपतिर्मात्मनः प्रायेण दूता वै मनोहरा शरन्ति तद्रूपगुणस्वभावा भूतानि विष्णो सुरपूजितानि दुर्दर्शलिङ्गानि माद्भुतानि रक्षन्ति तद्भक्तिमतः परेभ्यो मतस्य मर्त्यानथ सर्वतश्च धर्मं तु साक्षात् भगवत्प्रणीतं न वैर्विदुर्षयो नापि देवा न सिद्धमुख्या ह्यसुरा मनुष्या कुतस्य विद्याधरचारणादयः स्वयंभूर्नारद शम्भुकुमार कपिलो मनु प्रह्लादो जनको भीष्मो बलिर्वैयासकिर्वयं द्वादशे ते विजानीमो धर्मं भागवतं भटाः गुह्यं विशुद्धं दुर्बोधं यं ज्ञात्वामृतमश्नुते एतावानेव लोके अस्मिन् पुंसां धर्मपरस्मृता भक्तियोगो भगवती तन्नाम गृह्णादिभिः नामोच्चारणमाहात्म्यं परे नामोच्चारणमाहात्म्यं हरे पश्यति पुत्रपाः अजामिलोकेनैव मृत्युपाशादमुच्यते एतावतालमग्निर्हरणायं पुंसा संकीर्तनं भगवतो गुरुकर्मणां विकृष्णपुत्रम् अघवान् यदजामिलोऽपि नारायणेति म्रियमाणयाय मुक्तिं प्रायेण वेद तदिदं न महाशनोऽयं देव्या विमोहितम् अतिर्वत् मायमालं त्रय्यां जडीकृतिमतिर्मधुपुष्पितायां वैतानिके वहति कर्मणि युज्यमाना एवं विरमिष्य सुधियो भगवत्यनन्ते सर्वात्मना विदत्ते खलु भावयोगं
ते मे न दण्डमनयन्ति यत् यद्यमीषां स्यात् पातकं तदपि हन्त्युरुगायवादा ते देवसिद्धपरिगीतपवित्रगाथा ये साधवा सन्दृशो भगवत्प्रपन्ना तान्नोपसीदत हरगीर्तयाभिगुप्तान् नैषां वयं न च वयं प्रभवाम दण्डे तानाद्यमशतो विमुखान् मुकुन्द पादारविन्दमकरन्दसादजशनं निष्किञ्चनै परमहंसकुलैरसज्ञै जुष्टान् गृहे निरयवर्तमनिबध्यतृष्णान् जीवां न भक्तिं भगवद्गुणनामधेयं चेतस्न स्मरति तच्चरणारविन्दं कृष्णाय नु नमति अक्षिरे कदापि तानानयध्वमसतो अकृतविष्णुकृत्यान् तच्छम्यतास भगवान् पुरुषः पुराणो नारायणः स्वपुरुषैर्यदसत्कृतं न स्वानामहो न विदुषां रचिताञ्जलीनां शान्तिर्गरीयसि नाम पुरुषाय भुम्ने तस्माद् संकीर्तनं विष्णोर्ज गजनमङ्गलं हंसां महतामपि कौरव्यं विद्वैकान्तिकनिष्कृतं शृण्वतां गृह्णयतां वीर्यामुद्दामानि हरेर्मुहुः यथा सुजातया भक्त्या शुद्धेनात्मावृतादिवि कृष्णाङ्घ्रिपद्ममधुर्णिन पुनर्विशिष्टमाया गुणेषु रमते वृजनावहेषु अन्यस्तु कामस्तात्मरजः प्रमाष्टुर्निहेत कर्म यतैव रजः पुनः स्यात् इत्थं स्वभर्तृगदितं भगवन्महित्वं संस्मृत्य विस्मृतियोऽयं किङ्किरास्ते नैवाच्युताश्रयजनं प्रतिशङ्कमाना दृष्टं च विद्यति तथा ब्रवीस्मराजन् इतिहासम् इमं गुह्यं भगवान् कुम्भसम्भवा कथयामास मलययासीनो हरिमर्शयन् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे यमपुर संवादे तृतीयोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। चतुर्थोऽध्यायः। राजोवाच देवासुरनृणां सर्गो नागानां मृगपक्षिणां सामासिकस्त्वां प्रोक्तो यस्तु स्वायाम्भुवन्तरे तस्यैव व्यासमीक्षामि ज्ञातुं ते भगवन् यथा अनुसर्गं यया सक्तं ससर्ज भगवान् परः सूतुवाच इति सम्प्रश्नमाकर्ण्यं राजर्षे बादरायणी प्रतिनन्द्य महायोगी जगाद मुनिसत्तमा श्रीशुकुवाच यथा प्रचेतसा पुत्रा दश प्राचीनवर्षा अन्ताः समुद्रानुदुग्मग्नाददृशुर्गां दुर्मैर्वृताम् दुर्मेभ्यः क्रुध्यमानास्ते तपोदीपितमन्वयः मुकुतो वायुमग्निं शास्त्रजुस्तदीक्षया ताभ्यां निहृदमानांस्तानापुलभ्य कुरुद्वः राजोवाच महान् सोमो मन्युं प्रशमयन्निव मां द्रुमेभ्यां महाभागो दीनेभ्यो द्रोदुर्मर्हत विवर्धयिषयो यूयं प्रजानां पतयः स्मृताः अहो प्रजापतिर्भगवान् हरिव्ययः वनस्पतिनोषधीश्च ससर्जोर्मिषं विभु अन्नचाराणां चराय पदं पादचारिणाम् अहस्ताहस्तयुक्तानां द्विपदां च चतुष्पदा यूयं च पित्रानवादिष्टा देवदेवेन शानगा प्रजासर्गाय हि कथं वृक्षान् निर्दग्धुर्मर्हत आदितिष्ठत सतां मार्गं कोपं यच्छत दीपितं पित्रा पितामहेनापि जुष्टं वै प्रपितामहे ताकानां पितरौ बन्धु दृश्या पक्ष्मस्त्रिया पति प्रजानां भिक्षूणां गृह्यानां बुधश्रूयत अन्तर्देहेषु भूतानामात्मास्ते हरिरीश्वरा सर्वं तद्विष्णुमियच्छेदमेवं वस्तुषितौ यशौ यः समुत्पतितं देहाकाशान्यमुल्बणं यः समुत्पतितं देहाकाशान्यमन्युमुल्बणम् आत्मजिज्ञासया यच्छेत सगुणानति वर्तते अलं दग्धैर्धूमैर्दीनैरखिलानां शिवमस्तु वः वाक्षि हे सांवरा कन्यां
पत्नीत्वे प्रतिगृह्यताम् इत्रामन्त्रवरारोहां कन्यामाप्स आप्सरसीं नृप सोमो राजो ययो दत्त्वा ते धर्मेणोपयेमिरे तेभ्यस्तस्यां समभवद्दक्षा प्राचेत सा किल यस्य प्रजा विसर्गेण लोका आपूरिताश्रया यथा ससर्ज भूतानि दक्षो दुहितवत्सलः हरेत सा मनसा चैवं तन्ममावाहिता शृणो मनसैव सृजत पूर्वं प्रजापतिरिमाः प्रजाः देवासुरमनुष्यादीन्नभस्थलजलौकशाः तं बृहन्तमालोक्य प्रजासर्गं प्रजापति विन्ध्यपादानुपवृज्य सोऽवचरद दुष्करतपात् तत्राघमर्षणं नाम तीर्थं पापहरं परम् ओपिस्पृश्यानुशवनं तपसा तोषयद्धरिम् अस्तौषीद्धस गुह्येन भगवन्तं मधोक्षजं तुभ्यं तदभिधास्यामि कस्यातुष्यत यतो हरि प्रजापतिरुवाच नमा पराया विदत्थानुभूतये गुणत्रयाभासनिमित्तबन्धवे अदृष्टधाम्ने गुणतत्त्वविद्विनिवृत्तिमानाय ददशम्भुवे न यस्य सख्यो पुरुषैवेति सख्यो सखा वसन् संवसता पुरेऽस्मिन् गुणो यथा गुणिनो व्यक्तदृष्टेस्तमहेशाय नमस्करोमि देयोऽसोऽक्षामनो भूतमात्रा नात्मानमन्यं च विदुः परं यत् सर्वं पुमान् वेद गुणास्य तज्ज्ञो न वेद सर्वज्ञमनन्तिमीडे यतोपरामो मनसो नाम रूपस्य दृष्टस्मृतिसम्प्रमोषात् यैते केवलया स्वसंस्थया हंसाय तस्मै शुचिसन्ध्यने नमः मनीषिणोऽन्तर्हृदि सन्निवेशितं स्वभक्तिर्भिर्नवभिश्च त्रिवृद्धिं यथा दारुणी पाञ्चदस्यं मनीषया निष्कर्षन्ति गूढं स वै ममासेन विशेषमाया निषेध निर्माणसुखानुभूतिः सर्वनामा स च विश्वरूपा प्रसीदितामानिरुक्तात्मशक्तिः यद्यन्निरुक्तां वचसा निरूपितं धियाक्षभिर्वा मनसावोत यस्य मा भूतस्वरूपं गुणरूपमि तत्तत् स वै गुणापाय विसर्गलक्षणा यस्मिन् यतो येन च यस्य यस्मै यदयो यथा कुरुते कार्यते च परावरेषां परमं प्राक् प्रसिद्धं तद्ब्रह्म तद्ते दुरनुक्यदेकं यच्छक्तयो वततां वादिना वै विवादसंवादभुवो भवन्ति कुर्वन्ति चैषां मुहुरात्ममोहं तस्मै नमोऽनन्तगुणाय भूम्ने अस्तीति नास्ति च वस्तुनिष्ठयो रेखस्तयोर्भिन्नविरुद्धधर्मयो अवेक्षितं किञ्चन योगसाङ्ख्ययो समं परं ह्यनुकूलं रहत्यतयो अनुग्रहार्थं भजता पादमूलम् अनामरूपं भज भगवानन्तः नामानि रूपाणि च जन्मकर्मभिर्भेजे च मह्यं परमः प्रसीदतु या प्राकृतिर्ज्ञानपतैर्जनानां यथा स्वयं देहगतो विभाति यथानिलापार्थिमाश्रितो गुणं स ईश्वरो मे कुरुतान्मनोरथम् श्रीशुकवाच इति स्तुतः संस्तुवतः सः तस्मिन्नघमर्षणे आविरासीद् कुरुश्रेष्ठ भगवान् भक्तवत्सलः कृतपादः सुपर्णांसे प्रलम्बाष्टमहाभुजा चक्रशङ्खासि शर्मे सुधना पाशगदाधरा पीतवासा घनश्यामा प्रसन्नवदने क्षणा वनमालानि वीताङ्गोलसक् श्रीवत्सकौस्तुभः महाकिरीटकटकः स्फुरन् मकरकुण्डला काञ्चनङ्गुलीयवलयनुपुराङ्गदविभूषिता त्रैलोक्यमोहनं रूपं बिभ्रत त्रिभुवनेश्वरा
व्रतो नारदनन्दादै पार्षदै सूरयूथपैः स्तूयमानो अनुगायद्भिसिद्धगन्धर्वचारिणैः रूपं तन्महदाश्चर्यं विचक्षागतसाध्वसा ननाम दण्डवत भूपौ प्रहष्टात्मा प्रजापतिः न किञ्चनोदीरं धीरयुतं सकततीव्रया मुदा पूरितं मनोद्वारैर्दिन्यैव निर्झरैः तं तथावनतं भक्तं प्रजाकामं प्रजापतिं चित्तज्ञा सर्वभूतानां इदमाह जनार्दन। श्रीभगवानुवाच प्राचेतस महाभागससिद्धतपसा भवान् यच्छ्रद्धया मत्परया मयि भावं परं गतः प्रीतोऽयं ते प्रजानाथ यत्ते अस्योद्बृंहणं तपः ममेश कामो भूतानां यद्भूयासु विभूतया ब्रह्मा भवो भवन्तस्य मनोवा विबुधेश्वरा विभूतयो मम हेता भूतानां भूतिहेतवा तपो मे हृदयं ब्रह्मस्तनुर्विद्या क्रियाकृति अज्ञानी कृतवो जाता धर्मात्मा सवासुरा अहम् एवासमेवाग्रे नान्यद् किञ्चान्तरं बहिः संज्ञानमात्रविभक्तं प्रसुप्तमिव विस्मृता मय्यन्तगुणेऽनन्ते गुणतो गुणविग्रहा यदा आसीत् तद् एवाद्य स्वयंभू समभूदजः स वै यदा महादेवो मम वीर्योपविहिता मेनेम् खिलमिवात्मानमुद्यतः सर्गकर्मणि अथ मे अवितो देवस्तपो अतप्य तदारुणं नवविशेषो युष्मानेनादावसृजद्विभु येषां पञ्चजनस्याङ्गा दुहिता वै प्रजापते आस्निकीनां न पत्तिनित्वे प्रजेश प्रतिगृह्यतां मिथुनव्ययाधर्मस्त्वं प्रजा सर्गमिमं पुनः मिथुनव्यवाधर्मिण्यां भूरिशो भावयिष्यसि त्वत्यो वदस्तात् प्रजा सर्वा मिथुनी भूयमाया मदीयया भविष्यन्ति हरिष्यन्ति च मे बलिं। श्रीशुकुवाच इत्युक्तामिषयतस्तस्य भगवान् विश्वभावनः स्वप्नोपलब्धार्थम् इव ते तत्रैवान्तर्दधे हरिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे चतुर्थोऽध्यायः। बोलियो वृंदावन बिहारी लाल जी की जय। अथ पंचमोऽध्यायः। श्रीशुकुवाच तस्यां स पाञ्चजन्यं वै विष्णुमायो विबृंहिता हरयस्व संज्ञानयुक्तं पुत्रान् जनयद्विभो तदुपस्पर्शनादेव विनिर्धूतमलाशया धर्मे पारमहंसे चाप्रोतपन्यमतयोऽप्युत तेऽपि रेतपेवोग्रं पित्रादेशेन यन्त्रिता प्रजा विरुद्धे यत्तान् देवर्षितान् ददर्शहा उवाच चाथ हर्यश्वा कथं स्यस्त्रक्त वै प्रजा अदृष्टान्तं भूयो यूयं बालिशावत बालका तथैकपुरुषं राष्ट्रं विलं चादृष्टनिर्गमं बहुरूपां श्रियं चापि पुमांसां पुंसलीपतिं नदीम् उभयतो वाहं पञ्चाद्भुतं गृहं कच्चिद्वशं चित्रकथं चोरपव्यं स्वयं भ्रमिं कथं स्वपितुरादेशं विद्वांसो विभक्षिता अनुरूपम् अभिज्ञाये अहो सर्गं करिष्यता। श्रीशुकुवाच तन्निशम्यात् हरयस्वा औत्पत्तिकमनीषया वाचा कूटं तु देवर्षे स्वयं भीमवृषुर्धिया भूक्षेत्रं जीवसज्ञं यदनादिनिजबन्धनम् अदृष्ट्वा तस्य निर्माणं किं सत्कर्मभिर्भवेत् एकम् एवेश्वरतुर्यो भगवान् स्वाश्रया परा तं दृष्टाद्भवं पुंसां किं सत्कर्मभिर्भवेत् पुमान् नैवेति यद्गत्वा बिलस्वर्गगतो यथा प्रज्ञधामविदम् इह किमत सत्कर्मभिर्भवेत् नानारूपो आत्मनो बुद्धिः स्वैवैरीणेव गुणान्विता तन्निष्ठामगते यस्येह किम सत्कर्मभिर्भवेत् तत्सङ्गभ्रंशितैश्वर्यं संसरन्तं कुभार्यवत् तद्धीरबुधस्येह किम सत्कर्मभिर्भवेत्
सृष्टप्यप्यकरीमायां वेलाकुलान्तवेगितां मत्तस्य तां विज्ञस्य किं सत्कर्मभिर्भवेत् पञ्चविंशतिसत्त्वानां पुरुषोद्बुद्धर्पणम् अध्यात्मं बुद्धस्यैव किं सत्कर्मभिर्भवेत् ऐश्वरं शास्त्रमुत्सृज्य बन्धमोक्षानुदर्शनं विविक्तं पद्यमाज्ञाय किं सत्कर्मभिर्भवेत् कालचक्रं भ्रमितीक्ष्णं सर्वं निष्कर्षयज्जगत् स्वतन्त्रं बुधस्येह किं सत्कर्मभिर्भवेत् शास्त्रस्य विदुरादेशं नो यो न वेद निवर्तकं कथं तदनुरूपाय गुडविश्रम्यव्युक्रमेत् इति व्यवसिता राजन् हर्यस्वायैकचेतसा प्रयुस्तं परिक्रम्य पन्थामन अनिवर्तनं स्वब्रह्मणि निर्भात् ऋषिकेशपदाम्बुजे अखण्डं चित्तमावेशे लोकान् अनुचरन् मुनीनाशं निशम्य पुत्राणां नारदशीलशालिनाम् अन्वतप्यतकाशोचन् सुप्रजस्तं सुशापदं सभूयाः पाञ्चजन्यायामेजनपरिशान्विता पुत्रानाजयन् यद्दक्षा शबलाश्वान् सहस्रशः तेऽपि पित्रा समादिष्टा प्रजा सर्गे धृतप्रजा नारायणसरोजगमुरयत सिद्ध्या स्वपूर्वजाः तदुपस्पर्शनादेव विनिर्धूतमलाशया जपन्तो ब्रह्म परमं ते पुस्ते यत्र महत्तपा अब्दधा कतिचिन्मासान् कतिचिद्वायुः जना आराधयन् मन्त्रम् इमम् अभ्यस्यन्त इडस्पतिम् ॐ नमो नारायणाय पुरुषाय महात्मने विशुद्धसत्त्वधिष्णाय महाहंसाय धीमहि इति तानपि राजेन्द्र प्रतिसर्गधियो मुनिः उपेत नारद प्राहा वाचा कूटानि पूर्ववत् दाक्षयाणा संसृतगतो निगमं मम अन्विचिदानुपदवीं भ्रातॄणां भ्रातृवत्सला भ्रातॄणां प्रायणं भ्रात्रा योऽनुतिष्ठति धर्मवितिषा पुण्यबन्धो पुरुषो मरुद्भिषा मोदते एताद्वियुक्तः प्रयो नारदो अमोघदर्शना तेऽपि चान्वगन्मार्गं भ्रातॄणामेष मारिष सदृशीनं प्रतीचीनं परस्यानुपथं गता नाद्यापि ते निवर्तन्ते पश्चिमायां नीरिव एतस्मिन् काल उत्पातान् बहून् पश्यन् प्रजापति पूर्वन्नारदकृतं पुत्रानाशमुमाशृणोत् चुक्रोधनारदयासौ पुत्रशोकविमूर्छिता देवर्षिमम् उपलभ्याः रोषादिस्फुरिताधरः दक्षुवाच अहो असाधो साधूनां साधुलिङ्गेन नस्त्वया असाधुकार्यर्वकाणां भिक्षोर्मार्गं प्रदर्शिता ऋणस्त्रिभिर्मुक्तानाम् इमांसतिकर्मणां विद्याता श्रेयसा पापा लोकयोरुभयो कृता एवं त्वयं निरनुक्रोशो बालानां मतिभिरुद्धरे पार्षदमध्ये चरसि यशोभा निरपत्रपा ननु भागवता नित्यं भूतानुग्रहकातरा नृत्ये त्वां सहोद्रग्नं वैरङ्करमवैरिणां नेत्थां पुंसां विरागा स्यात् त्वया केवलिनां मृषा मन्यसे यद्युपशमं स्नेहं पाशनिकृन्तनं नानुभूय न जानाति पुमान् विषयतीक्ष्णतां निर्विद्येत स्वयं तस्मानं यथा विमन्यधीपरय्य यस्त्वन्यं कर्मसन्धानां साधूनां ग्राम्येधीनां कृतवानसि दुर्मदं विप्रियं तवमर्षितं तन्तुकन्तनं यनस्त्वमभद्रमचरं पुनः तस्मान् लोकोऽसु ते मूढ न भवेद् भ्रमतः पदं श्रीशुकुवाच प्रतिजग्राह तड्वाढं नारदः साधु सम्मतः एतावान् साधुवादो हि तितिक्षेतेश्वरा स्वयम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे नारदशापो नाम पंचमोऽध्यायः। बोले वृंदावन बिहारी लाल जी की जय। षष्ठोऽध्यायः। श्रीशुकुवाच तथा प्राचेतसो वसिक्या
ततः प्राचीत् सोऽसिक्यामनुनीयता स्वयंभुवा षष्ठीं सञ्जनयामास दुहिता पितृवत्सला दशधर्मायकान्योदिष्टतृणवदत्तवान् भूताङ्गिराग्रसात् द्वे देताक्षाय चापरा नामधेयानि यमूषां तं शापन्तया त्वं शापत्यानां च मे शृणु यासां प्रसूतिर्वसवैर्लोका आपूरिताश्रया भानुर्लब्धा कुब्जामिर्विश्वासाद्या मरुत्वती वसुर्मुहूर्ता संकल्पा धर्मपत्न्या सुतां शृणु भानोस्तु देवऋषभ इन्द्रसेनस्ततो नृप विद्योताशिलम्बायास्ततस्य स्तने विद्योताशिलम्बायास्ततस्य स्तनयिन्नवः ककुभा सङ्कटस्तस्य कीकटस्तनयो यथा भुवो दुर्वाणि जामेया स्वर्गो नन्दिस्ततोऽभवत् विश्वदेवास्तु विश्वायाम् अप्रजास्तान् प्रचक्षते साध्यो गणस्तु साध्याय अर्थसिद्धिस्तु तत्सुता मरुत्वांस जनयन्तस्य मरुत्वयं बभूवता जयन्तो वासुदेवांस उपेन्द्रम् इति यं विदुः मुहूर्तिका देवगणा मुहूर्तायास जज्ञिरे ये वै फलं प्रयच्छन्ति भूतानां स्वस्वकालजं संकल्पायास संकल्पा कामा संकल्पजा स्मृता वशो पुत्रास्तेषां नामानि मे शृणु द्रोणो प्राणो दोर्को अग्निदोषो वसुर्वावशो द्रोणस्याभिमते पत्न्या हर्षशोकभयादया प्राणस्य ऊर्जस्वती भार्या सहायु पुरोजवा दुर्वस्य भार्या धरिणरसूत विविधा पुरा अर्कस्य वासना भार्या पुत्रास्तर्दादया स्मृता अग्निर्भार्या वसुर्धारा पुत्रा द्रविणकादया अस्कन्दस्य कृत्तिका पुत्रो ये विशाखादयस्तथा दोषस्य सर्वरी पुत्रा शिशुमारोहरे कलाः वसोराङ्गिरसो पुत्रो विश्वकर्मा कृतिपति ततो मनुष्याक्षुषो भूद विश्वे साध्या मनुसुताः विभावसोरसुतोषाव्युष्टं रोचिषमातपम् पञ्चयामोऽत भूतानि येन जागृति कर्मसु स्वरूपासु तभूतस्य भार्या रुद्रांश्च कोटिशः रैवतो वजो भवो भीमो वामोग्रो वृषाकपि अशेकपादनिर्बुध्नो बहुरूपो महानिति रुद्रस्य पार्षदाश्चान्ये घोराभूतविनायकाः प्रजापतेरङ्गिरसा स्वधा पत्नी पितृनथ अथर्वङ्गारि संवेदं पुत्रत्वे चाकरोत्सति कृष्वासोरसि भार्यायां धूम्रकेशमजीजनत धिषणायां वेदशिरो देवलं ययुनं मनुं ताक्षर्यस्य विनता कद्रुपतङ्गी यामिनीति च गानयामनि सालभानथ सुपर्णासूतगरणं साक्षात् यज्ञेश वाहनं सूर्यसूतं मनूरं च कद्रुर्नागामनेकसा कृत्तिकादीन् नक्षत्राणादीनोपत्यंस्तु भारत दक्षसापातसो अनपत्यस्तासु यक्ष्मग्रहार्दिता उना प्रसाद्य तं सोमा कलालेभेक्षयेदिता शृणुनामानि लोकानां मातॄणां शङ्कराणि च अथ कश्यपपत्नीनां यत्प्रसूदतमिदं जगत् तिथिर्धनुकाष्ठारिष्टासुरसायिला मुनिक्रोधवसा ताम्रासुरभिसरसा शर्मातिमिः तिमिर्यादो गणा आसन् स्वापदा शर्मासुतासुरभिर्महिषा गावो ये चान्ये द्विषभारिपताम्रायास्येन गृध्याद्या मुनेरप्यरसरसां गणा तद् शूकादया सर्पा राजन् क्रोधवशात्मजा इलाया भूरुवः सर्वे यातु धानाश सौरुषा आदिष्ट्यायास गन्धर्वा काष्ठ्याया द्विषफेतरा सुतादनुरेकषष्टितेषां प्राधानिकान् शृणु
दुर्मुधा संवरोरिष्टो हैग्रीयो विभावसु अयो मुखा शङ्कुरिषा सर्वानु कपिलो रुणा पुलोमो वृषवर्षा चायैकचक्रो अनुता पनाद्धूम्रकेशो विरूपाक्षो विप्रचिन्तिष्य दुर्जयः सर्वानु सुप्रभां कन्याम् आवाहनमुचिकिल वृषपर्णवश्च शर्मिष्ठा यया तीर्णाहुषो बली वैश्वानरसुतायांस चतश्चार वैश्वानरसुतायांस चतस्रश्चारुदर्शना उपदानविहये शिरा पुलोमो कालका तथा उपदानविहिरण्याक्षा क्रतुर्हय शिरां नृप पुलोमां कालकां च द्वे वैश्वानरसुते तुकः उपयेमत भगवान् कश्यपो ब्रह्मचोदिता पौलोमा कालकेयास्य दानवा युद्धशालिना तयो षष्टिसहस्राणि यज्ञस्ते पितुः पिता जगान स्वर्गतो राजन्येका इन्द्रप्रियङ्करा विप्रचित्ता सिंहिकायां शतं चैकम् अजीजनत राहुज्येष्ठं केतुशतं गृहत्वं या उपागता अथा तथा श्रूयतां वंशो यो अदितेरनुपूर्वसा यत्र नारायणो देवा स्वांसेनावदरद्विभो विवस्वानर्यमा पूषा त्वष्टात् सविता भगा धाता विधाता वरुणो मित्रा शक्रारुक्रमः विवस्वता श्राद्धदेवं संज्ञासु यत वै मनुं मिथुनं च महाभागा यमं देवं यमीं तथा शैत्यं भूत्वाथ बडवाना सत्यो शुशुभे भुवि छायासनशरं लेभे सार्वणिं च मनुं तथा कन्यां चातपतिं यास्वैर्वर्वे संवरणं पतिं अर्यम्णो मातृका पत्नी तयो शर्षणया सुता यत्र वै मानुषी जातिर्ब्रह्मणा चोपि कल्पिता पूषानपत्यापिष्टादो भग्नदन्तो भवत्पुरा यो वसौ दक्षाय कुपितं जहास विवृद्विजा दैत्यानुजा भार्या रचना नाम कन्यका सन्निवेशतयोर्यज्ञे विश्वरूपस्य वीर्यवान् तं बभ्रिवे सुरगणा स्वस्त्रियं दृशतामपि विमतेन परित्यक्ता गुरुणा आङ्गिरसेन यत् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां षष्ठस्कन्धे षष्ठोऽध्यायः। बोलिए वृंदावन बिहारी लाल जी की जय। सियावर रामचंद्र भगवान की जय। उमापति महादेव जी की जय। अपने अपने गुरु गोविंद देव महाराज की जय। जय जय श्री सीताराम, जय जय श्री राधे श्याम।